ब्रह्ममुरारिसुरार्चितलिङ्गम् निर्मलभाषितशोभितलिङ्गम् जन्मजदुःखविनाशकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् देवमुनिप्रवरार्चितलिङ्गम् कामदहनकरुणाकरलिङ्गम् रावणधर्पविनाशनलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् सर्वसुगन्धसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गम् सिद्धसुरासुरवन्दितलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् कनकमहामणिभूषितलिङ्गम् दक्षसुयज्ञविनाशकलिङ्गम् फणिपतिवेष्टितशोभितलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम् कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारशुशोभितलिङ्गम् सञ्चितपापविनाशनलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् देवगणार्जितसेवितलिङ्गम् भावैर्भक्तिभिरेव चलिङ्गम् नकरकोटिप्रभाकरलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गम् सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशनलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम् सुरगुरु सुरोवरपूजितलिङ्गम् सुरवर परमपदम् परमात्मकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् लिङ्गाश्चकम् इदं पुण्यं यं पठे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते कोमलांसुके तनम् पूजं करिष्यामि एकबिल्वं शिवार्पणं दर्शनं बिल्ववृक्षस्य सर्पणम् स्वापनासनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणं सालग्रामेषु विप्रेषु ताटाकवनकूपयो यज्ञकोटिसहस्राणाम् एकबिल्वम् शिवार्पणम् दन्तिकोटिसहस्रेषु अश्वमे दशतानि च कोटिकन्यप्रदानेन एकबिल्वं शिवात्मकम् एकाञ्च बिल्वपत्राञ्च कोटियज्ञपदम् लभ्यते महादेवस्य पूजार्थम् एकबिल्वम् शिवार्पणम् काशीक्षेत्रनिवासम् च कालभैरवदर्शनम् गया प्रयोगो शिवार्पणम् उमाय एकबिल्वम् शिवार्पणम् उमायसहदेवशवाहनम् नन्दिशङ्करम् मुच्यते सर्वपापेभ्यो एकबिल्वम् शिवार्पणम् विश्वम् दर्पणदृश्यमाननगरी तुल्यम् निजान्तर्गतम् पश्यन्नात्मनि मायया बहिरिवुद्भूतम् यदा निद्रया यक्षात्कुरुते प्रबोधसमये स्वात्वानमेवादयम् तस्मै श्रीगुरमूर्तये नम इदम् श्रीदक्षिणामूर्तये बीजस्यान्तरिवाङ्कुरो जगदिदम् प्राज्ञिर्विकल्पम् पुनः मायाकल्पितदेशकालकलना वैचित्र्यचित्रीकृतम् माया महायोगी वहच्चेचया तस्मै श्रीगुरमूर्तये नम इदम् श्रीदक्षिणामूर्तये यस्त्वैस्वरणम् सदात्मकम् असत्कल्पार्धकम् भाषिते साक्षात्त्वमसीति वेदवचसा यो बोधयत्वाश्रिता यत्यक्षात्काराद्भव पुनरावृत्तिराम्भोनिदौ तस्मै श्रीगुरमूर्तये नम इदम् श्रीदक्षिणामूर्तये జ్ఞానం యొక్క శుక్షురాదికరణం ద్వారా బస్పందే జానామీతి మేవే భాత మనుబ్యేత సమస్తం జగతస్తస్మై శ్రీగ్రుమూర్త నమ ఇదం శ్రీదక్షిణా దేహం ప్రాణమీంద్రియాణ్య చలాం బుద్ధిం చ శూన్య విదో శ్రీబాళాంత జడోపహస్తమాృతి భాంత వృషం వాదిన మాయాశక్తి విలాసకల్పితమహావ్యామోహ సంహారిణే तस्मै श्रीगुरमूर्तये नम इदम् श्रीदक्षिणामूर्तये राघुग्रस्तदिवाकरेन्दु सदृशो मायासमुच्छादनात् सन्मात्रः करुणोपसंहारणो यो भूषुप्तवान् यज्ञत्राप्तमिति प्रबोधसमये यः प्रत्यग्नि ज्ञायते तस्मै श्रीगुरमूर्तये नम इदं श्रीदक्षिणामूर्तये बाल्यादिश्यपि जाग्रदीत् तदा सर्वा सर्वास्तव व्यावृता स्वानुवर्तमानमहामिद्यन्तः स्मरतं सदा स्वात्मानं प्रकटितकरोति भजतां यो भद्रया मुद्रया तस्मै श्रीगुरमूर्तये नम इदं श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स स्वामिसम्बन्धताः शिष्याचार्यतया तदैव पित्रा पुत्रात्मानभेदतः स्वप्ने जाग्रति वायेष पुरुषो माया परिभ्रामितः तस्मै श्रीगुरमूर्तये नम इदम् श्रीदक्षिणामूर्तये भूरम्भास्य नलो नीलोम्बरा महद्रो नामहांसुभ्वान् नित्याभातिचराचरात्मकमिदम् यस्त्वय्य मूर्ताष्टकम् नान्यत्किञ्चन विद्यते मृशताम् यस्तस्वात् स्वरम्भिभो तस्मै श्रीगुरमूर्तये नम इदम् श्रीदक्षिणामूर्तये सर्वात्ममिति स्फुटीकृतामिदं यस्मादमुस्मिंस्तवे केनास्य श्रवणा तदार्थमनाद्यज्ञान्याञ्च सङ्कीर्तनात् सर्वातत्ममहाविभूतिसहितम् स्वादीस्वरतं स्वताः सिद्धेत्तत् पुना पुन पुनर्दष्टा परिणतम् चैश्वर्यमव्याहतम् वटविटपि समीपे भूभा भूभागे निषण्णम् सकलमुनिनाम् जनानां ज्ञानदातारमरात् त्रिभुवनगुरुमीशम् दक्षिणामूर्तिदेवम् जननम् मरणम् दुःखम् च दक्षं नमामि गुरुमीशं दक्षिणामूर्तिदेवं जननं मरणं मरणम् दक्षं नमामि चित्रं वटतरोर्मूले वृद्धाशिष्याः गुरुशिष्य गुरुर्व्यासगुरोस्तु मौनम् व्याख्यानम् शिष्टास्तु चिह्नसंशयः ॐ नमः प्रणवार्ताय शज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः गुरवे सर्वलोकानां विषजे भवरोगिणां नितये सर्वविद्यानाम् दक्षिणामूर्तये नमः ममनम् वाक्या प्रकटितपरब्रह्मतत्त्वम् युवानाम् परिवर्ष्यते वर्षिष्य वर्षिष्यते वसद्दृष्टम् गणैर्वावृतम् ब्रह्मैनिष्ठेः आचार्येन्द्रियम् करकलितचिन्मुद्रमानन्दमूर्तिम् स्वात्मारामं मुदितवदनं मुदितवदनम् दक्षिणामूर्तये नमः